नमस्कार विद्यार्थी मित्रांनो, आज आपण आमोद या संस्कृत पुस्तकातील वाच्य परिवर्तनम हा भाग बघणार आहोत. अस्माभिः कर्तुवाच्यं कर्मवाच्यं च गतवर्षे पठिते. कर्तुवाच्यं क्रियापदं कर्तुपदं बोधयति. कर्मवाच्यं क्रियापदं कर्मपदं बोधयति. प्रीवियस इयर we learn कर्तुवाच्यं that is active voice and कर्मवाच्यं that is passive voice. अस्मिन् वर्षे वयं वाच्यपरिवर्तनं कथं करणीयम् इति पश्यामः. This year we have to learn प्रयोग परिवर्तनम that means change the voice. वाच्य म्हणजे काय? कोणत्याही वाक्याची बोलण्याची शैली अथवा कथन याला वाच्य असे म्हणतात. स्पीकिंग स्टाईल और नरेशन ऑफ एनी सेंटेन्स कॉल्ड वाच्य इन संस्कृत. वाच्य 3 प्रकारचे असतात. संस्कृते त्रिधा प्रयोगः भवति. के ते? प्रथम कर्तुवाच्यं, द्वितीयं कर्मवाच्यं, तृतीयं भाववाच्यं. कर्तृवाच्यं a sentence in which subject is important is called कर्तृवाच्य that is active voice. कर्मवाच्यं a sentence in which object is important that is कर्मवाच्यं that is passive voice. Third one is भाववाच्यं impersonal voice. भावे प्रयोग a sentence in which action or expressions is important is called impersonal voice that is भाववाच्यम अथवा भावे प्रयोग. कर्तुवाच्यम द्विधा भवति. सकर्मकम अकर्मकम. सकर्मकम means transitive, अकर्मकम means intransitive. Transitive also called सकर्मकम. कर्तृवाच्यम intransitive also called अकर्मकम कर्तृवाच्यम. कर्तृवाच्यम कथं भवति? कर्तृवाच्यम in which subject in प्रथमा विभक्ति, object in द्वितीया विभक्ति and verb as per the subject is called कर्तृवाच्य. For example, रामः ग्रंथं पठति. कर्तृपदं रामः in प्रथमा विभक्ति, ग्रंथम कर्मपदम in द्वितीया विभक्ति, पठति क्रियापदम प्रथमान्तपदानुसारम. यत्र रामः एकवचने अस्ति तदा पठति क्रियापदम अपि एकवचने अस्ति. यदा क्रिया कर्मपदम अपेक्षते तदा ते धातवः सकर्मकाः इति कथ्यन्ते. तानि वाक्यानि सकर्मकानि कर्तृवाच्यानि भवन्ति. यत्र कर्मपदं नास्ति अन्य कर्मपदस्य अपेक्षा यत्र न वर्तते ते धातवः अकर्मकाः इति कथ्यन्ते. तानि वाक्यानि कर्तृवाच्यानि एव किन्तु अकर्मकाणि भवन्ति. In transitive sentence, object is present, so it is called सकर्मकं कर्तृवाच्यम्. अकर्मकं कर्तृवाच्यम्. Example, मधुरा पतति. कर्तृपदं मधुरा, कर्मपदं नास्ति, क्रियापदं पतति. क्रियापदं प्रथमान्तपदानुसारम् अस्ति. कर्तृपदं प्रथमा विभक्ते, कर्मपदं नास्ति, प्रथमान्तपदानुसारम्. अत्र मधुरा एकवचनान्त अस्ति, तदर्थं पतति क्रियापदम् अपि एकवचनान्त अस्ति. In which sentence object is absent is called अकर्मकं कर्तृवाच्यं. कर्मवाच्यं passive voice. रामेण ग्रन्थः पठ्यते. कर्तृपदं तृतीया विभक्ते अस्ति, कर्मपदं प्रथमा विभक्ते अस्ति, क्रियापदं कर्मपदस्य अनुसरणं करोति. वाच्य परिचयः म्हणजेच इंग्लिशमध्ये त्याला आपण व्हॉइस असे म्हणतो. इंग्लिशमध्ये जसे ॲक्टिव्ह व्हॉइस आणि पॅसिव्ह व्हॉइस असतात त्याचप्रमाणे संस्कृत भाषेमध्ये ॲक्टिव्ह व्हॉइस
म्हणजे कर्तरी प्रयोग आणि पॅसिव्ह व्हॉइस म्हणजे कर्मणी प्रयोग. ऍक्टिव्ह व्हॉइसलाच कर्तृवाच्य असेही म्हणतात किंवा कर्तरी प्रयोग असेही म्हणतात व पॅसिव्ह व्हॉइसला कर्मणी प्रयोग किंवा कर्मवाच्य असेही म्हणतात. इथे काही वाक्य दिलेली आहेत. रामः ग्रंथम पठती. कर्तरी प्रयोगाचं वाक्य आहे कः पठती रामः पठती. म्हणजे या वाक्यामध्ये कर्ता कोण आहे? राम. कर्ता म्हणजे सब्जेक्ट राम आहे. दुसरं वाक्य रामेण ग्रंथः पठ्यते. कर्मणी प्रयोग कः पठ्यते ग्रंथः. दुसऱ्या वाक्यामध्ये ग्रंथ हे कर्म आहे म्हणजेच ऑब्जेक्ट. रामः ग्रंथम पठति. कर्तरी प्रयोग रामेण ग्रंथः पठ्यते. कर्मणि प्रयोग कः पठति रामः पठति. अत्र कर्ता प्रधान अस्ति. कः पठ्यते ग्रंथः पठ्यते. अत्र कर्म प्रधान अस्ति. यत्र कर्म प्रधान अस्ति तद् वाक्यं कर्मवाच्य उच्यते. यस्मिन् वाक्ये कर्ता प्रधान अस्ति तद् वाक्यं कर्तृवाच्यम् उच्यते. दोन्ही वाक्यांचा अर्थ सारखाच आहे परंतु प्रयोग भिन्न आहे. पहिला प्रयोग कर्तरी प्रयोग म्हणून ओळखला जातो, त्यालाच कर्तृवाच्य असे म्हणतात. दुसऱ्या वाक्यात कर्मणी प्रयोग आहे, त्यालाच कर्मवाच्य असे म्हणतात. अनयोः वाक्योः अर्थ समानः स्वरूपं किंचित भिन्नम् अस्ति. प्रयोगः भिन्नः अस्ति. प्रथमः प्रयोगः कर्तरी प्रयोगः, द्वितीयः वाक्ये कर्मणि प्रयोगः. एषः नामान्तरणम् अपि अस्ति. कर्मवाच्यं कर्तृवाच्यम् इति. Meaning of both the sentences are same but usage is different. First usage is known as active voice. It is also known as कर्तृवाच्य. And second usage is known as passive voice. It is also known as कर्मवाच्य. मधुरा पतति. यस्मिन् वाक्ये भावः प्रधान अस्ति तद् वाक्यं भाववाच्यम् उच्यते. मधुरा पतति. कर्तरी प्रयोग मधुरया पत्यते. भावे प्रयोग. अनयोः वाक्योः अर्थः समानः किंतु प्रयोगः भिन्नम् अस्ति. प्रथम वाक्ये कर्तरी प्रयोगः, द्वितीय वाक्ये भावे प्रयोगः. वरील दोन्ही वाक्यांचा अर्थ सारखाच आहे परंतु प्रयोग भिन्न आहे. पहिलं वाक्य कर्तरी प्रयोगात आहे व दुसरे वाक्य भावे प्रयोगात आहे. यालाच सरळ अर्थामध्ये असंही म्हणता येईल की सकर्मक धातूंचा प्रयोग कर्तरी तसेच कर्मणी प्रयोगात होतो, त्याचप्रमाणे अकर्मक धातूंचा प्रयोग कर्तरी प्रयोग व भावे प्रयोगामध्ये केला जातो. एतेन अन्येन मार्गेण अपि विवर्तुं शक्यते. धातवः सकर्मकाः सन्ति, धातवः अकर्मकाः अपि सन्ति. सकर्मकः धातूनां प्रयोगः द्विधा भवति. कर्तरी प्रयोगः कर्मणि प्रयोगः इति. एवमेव अकर्मक धातूनाम् अपि प्रयोगः द्विधा भवति. कर्तरी प्रयोगः भावे प्रयोगः इति. जर क्रिया कर्त्याचं अनुसरण करत असेल तर ते कर्तृवाच्य वाक्य असते. जर क्रिया कर्माचे अनुसरण करत असेल तर ते कर्मवाच्य वाक्य असते. क्रिया जर कर्त्याचं अनुसरण करत नसेल म्हणजे समजून घ्यायचे की हे कर्तृवाच्य नाही. क्रिया जर कर्माचे अनुसरण करत नसेल तर ते कर्मवाच्य नाही असे समजावे. क्रिया जर कर्त्याचं पण अनुसरण करत नसेल व कर्माचं पण अनुसरण करत नसेल तर ते वाक्य भाववाच्य म्हणून ओळखावे. Above both sentences meaning are same but usage is different. First usage is known as active voice कर्तरी प्रयोगः and second sentence is a भावे प्रयोग impersonal voice. In other word we say that root word are transitive सकर्मक and intransitive अकर्मक. In active and passive voice transitive sakarmak root words are used. Similarly intransitive akarmak
used in active voice and impersonal voice. That means कर्तरी प्रयोग, भावे प्रयोग. कर्तरी प्रयोग आणि कर्मणी प्रयोग धातूंच्या पुढे य जोडला जातो, नंतर आत्मनेपदम असते. वस्तुतः धातूमध्ये यकार भवति, अनन्तरं ते प्रत्ययः भवति. कर्मवाच्य क्रियापदसूत्रं मूलधातुः धन य धन आत्मनेपदीय कालार्थ प्रत्ययः तं नाम मध्ये कश्चितः यकारः भवति. रूपाणि एतेन क्रमेण भवति. पठ्यते पठ धनय धनते पठ्यते. लिख्यते लिख धनय धनते लिख्यते. गम्यते गम धनय धनते गम्यते. विकस्यते विकस धनय धनते विकस्यते. अत्र पठ्यते लिख्यते गम्यते विकस्यते इत्यादि रूपाणि वयं प्रयुक्तवन्तः. ते लट् रूपाणि. कर्तरिपदम. Subject is important. Verbs takes the same purush and vachanam of the subject. In karmanipadam, karma is important. Verbs takes the same purush and same vachanam of the karma. रूपम कथं भवति? क्रिया गच्छति रूपम भवति गम्यते. क्रिया खादति रूपम खाद्यते. क्रिया ददाति रूपम भवति दीयते. एते सर्वेपि लट् रूपाणि. कर्मवाच्यं क्रियापद सूत्रम फॉर्म्युला. पैसिव वॉइस फॉर्म्युला इज इक्वल टू रूट वर्ड प्लस सफिक्स य प्लस सफिक्स ते. अधुना वाच्य परिवर्तनं पश्यामः. नाउ वी सी हाउ टू चेंज द वॉइस. सकर्मकं कर्तृवाच्यं तः कर्मवाच्यं. द्वितीय अकर्मकं कर्तृवाच्यं तः भाववाच्यं. परिवर्तनं भवति. सकर्मकर्तृवाच्यं कथं? रामः ग्रन्थं पठति. परिवर्तनं भवति कर्मवाच्ये रामेण ग्रन्थः पठ्यते. बहुवचनान्त भवति तदा बालकः ग्रन्थान् पठति. परिवर्तनं कर्मवाच्य बालकेन ग्रन्थाः पठ्यन्ते. ग्रन्थं कर्मपदं बहुवचनान्त तदा क्रियापदमपि बहुवचनान्त भवति. कर्ता यदि एकवचनान्त तदा क्रियापदमपि एकवचनान्त भवति. अत्र रामः कर्तृपदं प्रथमा विभक्ते अस्ति. ग्रन्थं कर्मपदं द्वितीया विभक्ते अस्ति. पठति क्रियापदं प्रथमान्तपदानुसारम् अस्ति. कर्मवाच्ये परिवर्तनं यदा वयं कुर्मः तदा कर्तृपदं रामेण तृतीया विभक्ते भवति. ग्रन्थः कर्मपदं प्रथमा विभक्ते भवति. पठ्यते क्रियापदं प्रथमान्तपदानुसारम्. अकर्मकर्तृवाच्यं कथं परिवर्तनं भवति? मधुरा पतति. अत्र एकवचनान्तवाक्य अस्ति. परिवर्तनं भाववाच्ये कथं? मधुरया पत्यते. यदा कर्ता बहुवचनान्त अस्ति तदा बालिकाः पतन्ति. भाववाच्य परिवर्तनं बालिकाभिः पत्यते. मधुरा पतति अस्मिन् वाक्ये मधुरा कर्तृपदं प्रथमा विभक्ते अस्ति. अत्र कर्मपदं नास्ति. तं नाम अकर्मकं कर्तृवाच्य अस्ति. पतति क्रियापदं प्रथमान्तपदानुसारं भवति. कर्तृपदम् एकवचनान्त अस्ति तदर्थं पतति क्रिया अपि एकवचनान्त अस्ति. भाववाच्य परिवर्तनं कथं? मधुरया पत्यते. मधुरया कर्तृपदं तृतीया विभक्ते अस्ति. अत्र कर्मपदं नास्ति. पत्यते क्रियापदं नित्यं प्रथम पुरुष एकवचने तिष्ठति. सकर्मकर्तृवाच्यं वाच्यपरिवर्तनं कर्मवाच्यम्. अकर्मकर्तृवाच्यं परिवर्तनं भाववाच्यं. ट्रांसिटिव एक्टिव वॉइस convert into passive voice. That means सकर्मक कर्तृवाच्यम
convert into karmavachyam, and intransitive active voice convert into impersonal voice. That means अकर्मक कर्तृवाच्यम convert into भावे प्रयोग भाववाच्यम. यदा वयं वाच्यपरिवर्तनं कुर्मः तदा काचित् नियमाः स्मरणीयम्. के ते नियमाः पश्यामः. अस्माभिः कर्तृवाच्यं कर्मवाच्यं च गतवर्षे पठिते. कर्तृवाच्यं क्रियापदं कर्तृपदं बोधयति वयं जानीमः. अधुना वाच्यपरिवर्तनं कथं. वाच्यपरिवर्तनीयं. कर्मणि प्रयोगामध्ये कर्मपद शब्द प्रथमा विभक्तीत असतो. कर्मपद शब्द जर नपुंसकलिंग असेल तर कर्तरी आणि कर्मणी प्रयोगामध्ये त्याचे रूप समान असते. कर्मणी प्रयोगे कर्मपदम शब्दम प्रथमा विभक्तमेव भवति. कर्मपदम यदि नपुंसकलिंगम भवेत् तदा कर्तरी प्रयोगे कर्मणी प्रयोगे च रूपम समानं भवति. In passive voice, object always in prathama vibhakti. If object word is neuter gender, then passive voice its form are same. For example, maya गानं गीयते, मया पुस्तकं पठ्यते, शिक्षकेन वाक्यम् उच्यते. यदा कर्तृपदं पुल्लिंग भवेत् तदा कर्तरी प्रयोगे कर्मपदं प्रथमा द्वितीया विभक्ते अस्ति. कर्मणी प्रयोगामध्ये कर्मपदम शब्द प्रथमा विभक्तीत असतो. कर्मपदम शब्द जर पुल्लिंग असेल तर कर्तरी आणि कर्मणी प्रयोगामध्ये त्याचे रूप भिन्न असते. उदाहरणार्थ शिक्षकः छात्रं पाठयति, शिक्षकेन छात्रः पाठ्यते. In passive voice, object word is always in prathama vibhakti. If object word in masculine gender, then in active voice and passive voice their form are different. जर कर्मपदम स्त्रीलिंगम असेल तर रूप अशा प्रकारे बनेल. यदि कर्मपदम स्त्रीलिंगम भवति तर्हि कथं रूपं भवति. सा वार्तां जानाति. अत्र कर्मपदं द्वितीयान् अस्ति. तया वार्ता ज्ञायते. अत्र कर्मपदं प्रथमान्त अस्ति. एवमेव रूपे भेदः अस्ति. If object word in feminine gender, then the form will be in this way. कविना काव्ये क्रियेते, यात्रिणः नगरे गम्येते. कर्मणी प्रयोगामध्ये कर्म प्रधान असते. क्रियापद कर्माचे अनुसरण करते. जर कर्मपद एकवचन असेल तर क्रियापद देखील एकवचनात असते. जर कर्मपद अनेक वचनात असेल तर क्रियापद देखील अनेक वचनात असते. उदाहरणार्थ गणेशेन मोदकौ खाद्येते. कर्तृवाच्य शब्द एकवचनांत द्विवचनांत बहुवचनांत अपि भवितुम् अर्हति. कर्मणि प्रयोगे तथा भावे प्रयोगे च कर्तृवाच्य शब्दः तृतीयान्त विभक्त्या एव भवेत्. कर्मणि प्रयोगे कर्मपदं शब्द प्रथमा विभक्तमेव भवति. कर्मपदं यदि नपुंसकलिंगं भवेत् तदा कर्तरि प्रयोगे कर्मणि प्रयोगे च रूपं समानं भवति. यदा लिंगं भिन्नं भवति तदा कर्मपदम् अपि भिन्नं भवति. कर्तरि प्रयोगे कर्मपदं द्वितीयान्त अस्ति. कर्मणि प्रयोग कर्मपदं प्रथमान्त अस्ति. कर्मणि प्रयोग कर्तृपदं सततम् एकवचनान्त अस्ति. एतद् न कर्मवचनम् अकस्मात् द्विवचनेन अस्ति बहुवचनेन भवति इति. कर्मवाच्यामध्ये कर्मपद हे नेहमी प्रथमा विभक्तीतच असेल असं नाही. ते द्वितीया विभक्तीत सुद्धा असू शकते. कर्मणि वाक्ये कर्मपदं प्रधान अस्ति. क्रियापदं कर्मपदस्य अनुसरणं करोति. यदा कर्मपदम् एकवचनान्त भवेत् तदा क्रियापदम् अपि एकवचनान्त भवेत्. यदा कर्मपदं द्विवचनान्त भवेत् तदा क्रियापद अपि द्विवचनान्त भवेत्. यदि कर्मपदं बहुवचनान्त भवेत् तदा क्रियापदम् अपि बहुवचनान्त भवेत्. In passive voice, subject word and object word are not always
singular form. It will be dvivachan or plural form also. In passive voice, object will be main. Verb follows object word. If object in singular form, then verb also singular form. If object word in plural form, then verb also in plural form. If object word in dvivachanantam, then verb also dvivachanantam.